श्रीलक्ष्मीनृसिंह मङ्गलाशासनम्। अपार करुणा सिन्धो निवारण परातिमान् विदारय हिरण्याक्ष विदारण नखायुधैः सर्ववेदान्तवेद्याय कारणाय महात्मने सर्वलोकशरण्याय श्रीनृसिंहाय मङ्गलम्। शेषिणे सर्ववस्तूनाम् वाञ्छितार्थप्रदायिने संश्रितानाम् सदा भूयात् श्रीनृसिंहाय मङ्गलम्। पवित्राणाम् पवित्राय प्रापकाय फलात्मने भद्राणामपि भद्राय श्रीनृसिंहाय मङ्गलम्। आदिवण्षठकोपाख्यैः मुनिवर्यैर्महात्मभिः समर्चिताय नित्याय श्रीनृसिंहाय मङ्गलम्। जगज्जन्मादिलक्ष्याय स्वेच्छास्वीकृतमूर्तये विध्वस्ताखिलहेयाय श्रीनृसिंहाय मङ्गलम्। ज्ञानानन्दस्वरूपाय ज्ञानशक्त्यादिसिन्धवे बन्धवे सर्वलोकानाम् श्रीनृसिंहाय मङ्गलम्। कायाधवपरित्राण भावितस्तम्भजन्मने ब्रह्मेन्द्रादिस्तुताय स्यात् श्रीनृसिंहाय मङ्गलम्। गुणलेशविहीनस्य सर्वहेयास्पदस्य मे मन्तून् क्षन्त्रेऽप्यनन्तान् स्यात् श्रीनृसिंहाय मङ्गलम्। श्रीनिवासयतीन्द्रोक्तम् लक्ष्मीनृहरिमङ्गलम्। ये पठन्ति महात्मानस्तेषाम् भूयात्तु मङ्गलम्।